Sri Subramanya Bhujangam, Learning Level 3. In this level, each stanza is recited twice in order to make memorizing and practicing easier. Now, stanza 1 to 10. सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः। सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्तिवक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदि द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम्। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदि द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम्। मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम्। मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम्। यदा सन्निधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे य आस्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यदा सन्निधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे य आस्ते तमीडे पवित्रं पराशक्तिपुत्रम्। यथाभ्येस्तरङ्गा लयं यान्ति तुङ्गाः तथैवापदः सन्निधौ सेवतां मे इतीवोर्मिपङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम्। यथाभ्येस्तरङ्गा लयं यान्ति तुङ्गाः तथैवापदः सन्निधौ सेवतां मे इतीवोर्मिपङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम्। गिरौ मन्निवासे नरायेधिरूढाः तदा पर्वते राजते तेधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु। गिरौ मन्निवासे नरायेधिरूढाः तदा पर्वते राजते तेधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः सदेवो मुदे मे सदा षण्मुखोऽस्तु। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम्। महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम्। लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं। सदा भावये कार्तिकेयं सुरेशम्। लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसञ्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। रणध्वंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनः षट्पदो मे भवत्क्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे। रणध्वंसके मञ्जुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनः षट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे। सुवर्णाभिदिव्याम्भरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमानां लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमानां। सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमानां लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमानाम्।